इदम् आकाशवाण्याः दिल्ली केन्द्रम् संस्कृतसौरभं कार्यक्रमान्तर्गतं श्रूयतां वार्ताः। वार्तायाः विषयः अस्ति संस्कृतभाषायां पत्रपत्रिकाः। वार्ताकाररूपेण समुपस्थिता वर्तते डॉक्टर आभाजा। वयम् अद्य संस्कृतभाषायां प्रकाश्यमानायाः पत्रपत्रिकायाः विषये चर्चां करिष्यामः। संस्कृतभाषा न केवलं प्राचीनतमा अस्ति इति कारणात् गौरवं भजति, अपितु अस्याः भाषायाः वैशिष्ट्यम् अस्याः सर्वकालिकता सार्वभौमिकता चापि अस्ति। अस्मिन् युगे अपि अनेके संस्कृतानुरागिभिः संस्कृतं पठ्यते, लिख्यते, नवोन्मेषं चापि विधीयते। छात्रैश्चापि संस्कृतभाषा पठ्यते, लिख्यते चापि। परमिदं तथ्यं चापि न विस्मरणीयं यत् अधिसंख्यकानां जनानां मनसि इयं धारणा दृढतां प्राप्ता अस्ति यत् आङ्ग्लभाषां विना जनः विकासस्य अभिलषितं स्थानं नैव प्राप्तुं शक्नोति। अस्यां परिस्थितौ संस्कृतभाषायाः गौरवरक्षणस्य प्रचारप्रसारस्य च दायित्वं केवलं सुपठितजनानां, पूर्वाग्रहमुक्तजनानां, धीरगभीरचिन्तकानां स्कन्धौ एव अस्ति। परम् एतादृशानां जनानां चापि संख्या अत्यल्पा नास्ति। एतद् एव कारणं यत् अद्यापि पुस्तकानि लिख्यन्ते, पत्रपत्रिकानां प्रकाशनं भवति, आकाशवाण्यां, दूरदर्शने चापि समाचारादयः प्रसार्यन्ते, वार्तावली चापि प्रसार्यते। अधुना स्वप्रस्तोतव्यस्य विषयस्योपरि अर्थात् संस्कृतभाषायां प्रकाश्यमानाः पत्रपत्रिकाः इति विषयोपरि आगच्छामः। अधुना अहं येषां पत्रपत्रिकादीनां नामोल्लेखं करोमि तेषाम् आधाराः वर्तन्ते यदा भारतसर्वकारस्य सूचना प्रसारण मन्त्रालयेन आरम्भे प्रयोगात्मकरूपेण 1974 तमे वर्षे जून मासे 30तमे दिनाङ्के प्रातः 9 वादने आकाशवाण्याः दिल्ली केन्द्रात् राष्ट्रीय प्रसारणत्वेन संस्कृतवार्तानां 5 मिनिटात्मिकां प्रसारणम् आरब्धम्। तदा प्रभृति महोदयः स्वसमाचारोपस्थापन कौशलेन, प्राविधिक कौशलेन च संस्कृतानुरागिणां मध्ये समादरं प्राप्नोति। नैतावदेव 1994 तमे वर्षे अगस्त मासे 21तमे दिनाङ्के रविवारे दूरदर्शनेन साप्ताहिकं संस्कृतवार्ता प्रसारणम् आरभ्य अभिनवं कीर्तिमानं प्रतिष्ठापितम्। प्रथमस्य साप्ताहिक राष्ट्रीय संस्कृतवार्ता प्रसारणस्य आरम्भः अपि अमुना कृतः। सखायः अधुना पत्रकारितायाः संक्षिप्तम् इतिहासं पश्यामः। 1866 ईस्व्यां जून मासस्य प्रथमतारिकायां काश्यां काशी विद्यासुधानिधिः इति नाम्नी पत्रिका प्रकाशिता, या प्रथम पत्रिकारूपेण उल्लिख्यते। ततः परम् आनन्दपत्रिका, गीर्वाण, शारदा, श्री, उषा, संस्कृत ग्रंथमाला, भारतश्री, संस्कृत रत्नाकरः, गंगानाचार्य रिसर्च जर्नल इत्यादयः प्रमुखतां भजन्ति। सखायः संस्कृत पत्रकारितायाः इतः प्रारब्धा यात्रा राष्ट्रस्य मुख्यधारायां मिलतु इति उद्दिश्य संस्कृतकर्मिणः अहोरात्रं प्रयतन्ते। अद्य 21शताब्द्याः तृतीये दशके भारतस्य प्रायः सर्वेषु राज्येषु, विदेशस्य चापि कतिपयेषु स्थानेषु संस्कृत पत्रपत्रिकाः प्रकाश्यन्ते। समग्रे भारते संस्कृत पत्रपत्रिकानां संख्या 20+100 मन्यते। 10 निमेषस्य स्वल्पे काले संस्कृत पत्रकारितायाः इतिवृत्तं विस्तरेण वर्णयितुं नैव शक्यते। परम् अहं संक्षेपेण अत्र कतिपयेषु अद्यतन समये प्रकाश्यमानेषु पत्रपत्रिकाणां नामोल्लेखं करोमि। यद्यपि नामोल्लेखं यान्त्रिकं वाचनं भविष्यति, परम् एतत् आवश्यकम्। कासाञ्चन प्रमुखानां संस्कृत पत्रपत्रिकानाम् अध्ययनेन प्रतीयते यत् विविधस्थानेभ्यः प्रकाश्यमानाश्च एताः पत्रिकाः प्रामुख्येन द्विविधाः लभ्यन्ते। तयोः अन्यतराः सन्ति शोधपत्रिकाः, यासु शोधलेखाः, प्राचीनग्रन्थाः, पाण्डुलिपयश्च मुख्यतया प्रकाश्यन्ते। अपराः पत्रिकाः सामान्यतया साप्ताहिक्यः, पाक्षिक्यः, मासिक्यः, द्वैमासिक्यः, त्रैमासिक्यः, षाण्मासिक्यः, वार्षिक्यः, द्विवार्षिक्यश्च सन्ति, यासु प्रायेण सर्वेषाम् अपि विषयाणां सामग्री मुद्रिता, विहिता, विधीयते च। अतएव संस्कृत पत्रकारिता वैविध्य समावेशिनी इति निश्चयेन सुसिध्यति। अस्मिन् श्रृंखलाक्रमे संस्कृत भारती 1999 तमे वर्षे बेंगलुरुतः
सम्भाषणसन्देशः इति मासिकपत्रिकां प्राकाशयत्। मासिकपत्रिकैषा स्वीयकलेवरसज्जायाः सरलसंस्कृतभाषायाः विषयवैविध्यस्य च कारणात् देशे विदेशेषु चातितरां लोकप्रिया प्रवर्तते। आगच्छत संक्षेपेण एतादृशानि कानिचन नामानि अवधिञ्च जानीमः। दैनिकपत्रेषु संस्कृतवर्तमानपत्रं, विश्वस्य वृत्तान्तं, प्रभातम् इत्यादीनां प्रचारः अद्यापि वर्तते। साप्ताहिकपत्रिकासु अमृतभाषा महत्वपूर्णं वर्तते। पाक्षिकपत्रेषु संस्कृतसंवादः, संस्कृतवाणी, हितवाणी, हितसाधिका, वाक्, संवित् इत्यादयः प्रमुखतां भजन्ति। मासिकपत्रिकासु संस्कृतबालसंवादः, गीर्वाणी, आर्षज्योतिः, अतुल्यभारतं, संस्कृतरत्नाकरः, संस्कृतसाम्प्रतं, सत्यानन्दं, श्रुतसागरः, सेतुबन्धः, दिव्यज्योतिः, रावणेश्वरकाननं, रसना, श्रग्धरा, लोकभाषा सुश्री, भारती, सरस्वती सौरभं, संस्कृतश्री इत्यादीनां नामानि प्रसिद्धानि। द्वैमासिकपत्रिकासु ऋतं, प्रियवाक् एते प्रमुखे स्तः। त्रैमासिकपत्रिकासु संस्कृतसम्मेलनम्, अर्वाचीनसंस्कृतं, संस्कृतप्रतिभा, संस्कृतमञ्जरी, संस्कृतवार्ता, अभिव्यक्तिसौरभं, दिशाभारती, देवसायुज्यं, संस्कृतसाहित्यपरिषत्पत्रिका, दूर्वा, नाट्यं, सागरिका, दिग्दर्शिनी, वसुन्धरा, लोकसंस्कृतं, परिशीलनं, वज्रगन्धा, संगमनी, विश्वभाषा, विश्वसंस्कृतं, स्वरमङ्गला, रचनाविमर्शः, अजस्रा इत्यादयः प्रमुखा। षाण्मासिकपत्रिकासु महास्विनी, आरण्यकं, निःश्रेयसम्, अभ्युदयः, भास्वती, कथासरित्, दृक्, वाकोवाकीयं, वैदिकज्योतिः, अभिषेचनं, संस्कृतमन्दाकिनी इत्यादीनां नाम सुधिभिः गृह्यते। वार्षिकपत्रिकासु संस्कृतविमर्शः, लोकप्रज्ञा आदयः प्रमुखाः सन्ति। एतादृशानां पत्रिकानां नामोल्लेखमेव प्रमाणयति यत् संस्कृतपत्रकारिता स्वोच्चासने विराजमाना अस्ति। एतद् अतिरिच्य अनेकाः ई-पत्रिकाः अपि सन्ति, येषु प्राची, प्रज्ञा, जाह्नवी, संस्कृतसर्जना, सम्प्रति वार्ताः इत्यादयः प्रमुखाः सन्ति। यद्यपि संस्कृतपत्रकारिता अन्यभाषापेक्षया विशिष्टा एव, तथापि संस्कृतवार्ताहराः, पत्रकाराश्च औपचारिकरूपेण शिक्षिताः भवन्तु इति लक्ष्यमादाय राष्ट्रीयसंस्कृतसंस्थान, श्री लाल बहादुर शास्त्री राष्ट्रीयसंस्कृतविद्यापीठे तुल्यानि संस्थानानि, विश्वविद्यालयाश्च संस्कृतपत्रकारितायाः पाठ्यक्रमान् आरभन्त। आशास्यते यत् एतेभ्यः संस्थानेभ्यो निर्गताः प्रशिक्षिताः संस्कृतस्य पूर्णकालिकाः पत्रकाराः, वार्ताहराश्च नूनं सक्रियाः भविष्यन्ति, अपि च वैविध्यसमावेशिन्याः संस्कृतपत्रकारितायाः कार्याणि प्रभावञ्च प्रवर्धयिष्यन्ति। सम्प्रति संस्कृतपत्रकारिता आधुनिकसञ्चारमाध्यमस्य सर्वविधक्षेत्रेषु, सामाजिकसञ्चारमाध्यमेषु चापि स्वोपयोगितां प्रभावं चापि स्थापयति। भवन्तः सर्वे संस्कृतसमाचारपत्रं, पत्रिकां च पठन्तु। आकाशवाण्यां, दूरदर्शनेषु चापि समाचारं शृण्वन्तु। भाषायाः अस्याः सौन्दर्यं, माधुर्यं, गाम्भीर्यं च अनुभवन्तु। सर्वेभ्यः संस्कृतपत्रकारेभ्यः, संस्कृतकर्मिभ्यश्च हार्दिक्यः सर्वेभ्यः संस्कृतपत्रकारेभ्यः, संस्कृतकर्मिभ्यश्च हार्दिक्यः मङ्गलकामनाः। अधुना भवन्तः संस्कृतसौरभम् इति कार्यक्रमं शृण्वन्तः आसन्। वार्ता आसीत् संस्कृतभाषायां पत्रपत्रिकाः। वार्ताकारः आसीत् डॉक्टर आभाझा। सममेव कार्यक्रममिदम् अत्रैव समाप्यते। नमो नमः।